श्री दीपलक्ष्मीस्तवम् अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्ल्याम् अगाधसम्पूर्णसरस्समाने गोसर्पिषापूरितमध्यदेशे मृणालतन्तुकृतवर्तियुक्ते पुष्पावतंसे तिलकाभिरामे परिष्कृतस्थापितरत्नदीपे ज्योतिर्मयीं प्रज्वलयामि देवीं नमाम्यहं मत्कुलवृद्धिदात्रीं सौदादिसर्वाङ्गनशोभमानां भो दीपलक्ष्मीप्रथितं यशो मे प्रदेहि माङ्गल्यममोघशीले भर्तुर्प्रियां धर्मविशिष्टशीलां कुरुष्व कल्याण्य कुकम्पयामां यान्तर्बृहिश्चापि तमोपहन्त्री सन्ध्यामुखाराधितपादपद्मा त्रयी समुद्घोषितवैभवासा हनन्यकामे हृदये विभातु बोधीपब्रह्मरूपस्त्वं ज्योतिषां प्रभुख्ययः आरोग्यं देहि पुत्रां च अवैधव्यं प्रयच्छ मे सन्ध्यादीपस्तवमिदं नित्यं नारी पठेत्तु या सर्वसौभाग्ययुक्त्या स्याल्लक्ष्यनुग्रहतः सदा शरीरारोग्यम् ऐश्वर्यम् अरिपक्षक्षयः सुखं देवी त्वदृष्टिदृष्टानां पुरुषाणां न दुर्लभम् इति श्रीदीपलक्ष्मीस्तवम्।